श्रीगुरुभ्यो नमः। हरिः ओम्। गणानां त्वा गणपतिगुं हवामहे कविं कवीनाम् उपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनशृण्वन्नोतिभिः सेदसाधनम् प्रणो देवी सरस्वती वाचेभिर्वाजिनीवती धीनामभिद्रयवतो गणेशाय नमः सरस्वत्यै नमः। श्रीगुरुभ्यो नमः। हरिः ओम्। ॐ सहस्रशीर्षं देवं विश्वाक्षं विश्वशम्भुवं विश्वं नारायणं देवमक्षरं परमं पदं विश्वतः परमान्नित्यं विश्वं नारायणगुं हरिं विश्वमेवेदं पुरुषत्तद्विश्वमुपजीवति अधिं विश्वस्यात्मेश्वरगुं शाश्वतगुं शिवमच्युतं नारायणं महाग्नेहं विश्वात्मानं परायणं नारायणपरो ज्योतिरात्मा नारायणः परः नारायणपरं ब्रह्म तत्त्वं नारायणः परः नारायणपरो ध्यानं नारायणः परः यस्य किञ्चित् जगत्सर्वं दृश्यते श्रूयतेऽपि वा अन्तर्बहिश्च तत्सर्वं व्याप्य नारायणस्थितः अनन्तमव्ययं कविगुं समुद्रेन्तं विश्वशम्भुवं पद्मघोषप्रतीकाशकं हृदयं चाप्यधोमुखम् अधोनिष्ट्याविदस्त्यान्तेनाभ्यामुपरि तिष्ठते ज्वालमालाकुलं भाति विश्वस्यायतनं महत् सन्ततगुं शिलाभिस्तुलं भत्याघोषसन्निभं तस्यान्ते सुशिरगुं सूक्ष्मं तस्मिन् सर्वं प्रतिष्ठितं तस्य मध्ये महानग्निर्विश्वार्चिर्विश्वतो मुखः सोऽघ्रभग्विभजन् तिष्ठन्नाहारमुजरः कविः तिर्यगोर्धमदस्याहीरश्मयस्तस्य सन्तता सन्तापयति स्वं देहमापादतलमस्तकः तस्य मध्ये वह्निशिखा अणीयोर्ध्वा व्यवस्थितः नीलतो यदमध्यस्था विद्युल्लेके भवाश्वरः नेवारशूकवत्तन्भे भीताभा आस्वत्यणूपमा तस्य आशिखाया मध्ये परमा आत्मा व्यवस्थितः स ब्रह्म स शिव स हरिसेन्द्र श्रोक्षर परमश्वराट् ऋतगं सत्यं परं ब्रह्म पुरुषं कृष्णमङ्गलम् ऊर्ध्वरेतं विरूपाक्षं विश्वरूपाय वै नमो नमः। नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात्। ॐ सहस्रशीर्षा पुरुषः सहस्राच्च सहस्रपात् स भूमिं विश्वतो भृत्वा अत्यतिष्ठद्दशाङ्गुलं पुरुष एवेदगुं सर्वं यद्भूतं यच्च भव्यम् उदामृतत्वशेषानः यदन्नेनातिरोहति एतावाणस्य महिमा अतोऽध्यायागुश्च पूरुषः आदोऽस्य विश्वाभूतानि कृपादर्श्यामृतं दिवे कृपादूर्त्वोदयेत् पुरुषः आदोऽस्य भवात् पुनः ततो विश्वं व्यक्रामत् शासनानशने अभि तस्मात् विराडजायत विराजो अधिपूरुषः सजादो अत्यरिश्चथ पश्चात् भूमिमधो पुरः यत्पुरुषेण हविषा देवा यज्ञमदन्वतः असन्तोऽस्यासीदाध्यं ग्रीष्म यद्मत्सरद्भविः सप्तास्यासन् परितयः त्रिसप्तः समिदकृताः देवायत्यघ्यन्तन्वानाः अभत्नन् पुरुषं वशं तैयज्ञं बर्हिषे प्रोक्षन् पुरुषं जातमकृतः तेन देवा अयजन्त आध्यार्षयश्च ये तस्मात् यज्ञात् सर्वोदः रजस्सामानि जग्गिरे छन्दागुंसिदग्गिरे तस्मात् यजस्तस्मान् जायत तस्मादश्वा जायन्त एके चोभयादतः गावोह जग्गिरे तस्मात् तस्मात् जाता अजावयः यत्पुरुषं वदतुः
कथिताव्यकल्पयन् कृतं किमस्य कौ बाहु काभूर्वादा उच्यते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यकृतः भूरोदस्य त्वैश्च अजायत चन्द्रमा मनसो जातः चक्षुः सूर्यो अजायत राजेन्द्रस्याग्निश्च प्राणाध्यायजायत नाभ्यामासिदन्तरिक्षम् शेष्णोभ्यौ समवर्तत अभ्याम् भूमिर्दशस्तोत्रात् तथा लोकागुम्बकल्पयन् वेदाह वेदम् पुरुषम् महान्तम् आदित्यवर्णम् तमसस्तु भारे सर्वाणि रूपाणि विचित्यधीरः रामाणि कृत्वा विवदनि यदास्ते रामुरस्ताद्यमुदा जहार चक्रप्रविद्वान् प्रतिसत्तपस्रजः एवं विद्वान्नमृतैः भवति अन्यः पन्था अयनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् येहनाकम् महिमानस्तु सन्ते यत्र पूर्वे साध्या सन्ति देवाः अभ्यः सम्भोधप्रसुर्वैरस आच्छ विश्वकर्मणः समवर्तसादि तस्य त्वष्टा विदधद्रूपवेदे तत्पुरुषस्य विश्वमाचारमग्ने वेदाहमेदम् पुरुषम् महान्तम् आदित्यवर्णम् तमसः परस्तात् त्वमेवम् विद्वान्नमृतैः भवते अन्यः पन्था विद्यते हनाय प्रजापतिश्रुतिगर्भे अन्तः अजायमानो बहुधा विजायते तस्य देहाः परिजानन्ति योनिम् मनेक्षीणाम् पदमिच्छन्ति वेदसः यो देवेभ्यः दपते यो देवानाम् पुरोहितः पूर्वो यो देवेभ्यो जातः नमो रुचाय ब्राह्मये ऋषम् ब्राह्मम् जनयन्तः देवा अग्रे तदब्रुवन् यस्त्वैवम् ब्राह्मणो विद्यात् तस्य देवा असंवसे येश्चते लक्ष्मीश्च मत्यो अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनौ व्याख्यम् इष्टम् मनिषाणाम् अमुम् मनिषाणाम् सर्वम् मनिषाणाम् तच्छय्योरावृणीमहे गातुम् यज्ञाय गातुम् यज्ञपतये दैवीर्भक्तिरस्तुनः स्वस्तिर्मानुषेभ्यः ऊर्ध्वम् दिगादवेदम् अन्नोऽस्तु द्विपदे चतुष्पदे ॐ शान्तिः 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 सहना भवतु सहनो भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्तिः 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 श्रीगुरुभ्यो नमः हरिः ओम् सुंदर सुंदर विनायका सुंदर सुंदर विनायका सुंदर सुंदर विनायका सुंदर सुंदर विनायका शुभ मंगलदायक विनायका मंगलदायक विनायका विघ्न कोटि विमल गजानन
करो मेरे साईं। पार करो मेरे बाबा, मेरा पार करो मेरे साईं।
विठ्ठला जय करुणा सिंधू विठ्ठला जय शांति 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 समस्त लोक सुखिनो भवन्तु समस्त लोक सुखिनो भवन्तु समस्त लोक सुखिनो भवन्तु शांति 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 जय बोलो भगवान श्री सत्य साई बाबा जी की